ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता अष्टादशोऽध्यायः। अष्टादशोऽध्यायः। मोक्षसंन्यासयोगः। मोक्षसंन्यासयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। यदग्रे चानुबन्धे च। यदग्रे चानुबन्धे च। सुखं मोहनमात्मनः। सुखं मोहनमात्मनः। निद्रालस्य प्रमादोत्थं। निद्रालस्य प्रमादोत्थं। तत्तामसमुदाहृतम्। तत्तामसमुदाहृतम्। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः। निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम्। निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम्। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः। निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम्। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः। निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम्। न तदस्ति पृथिव्यां वा। न तदस्ति पृथिव्यां वा। दिवि देवेषु वा पुनः। दिवि देवेषु वा पुनः। सत्त्वं प्रकृतिजैर्मुक्तम्। सत्त्वं प्रकृतिजैर्मुक्तम्। यदेभिः स्यात् त्रिभिर्गुणैः। यदेभिः स्यात् त्रिभिर्गुणैः। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः। सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः। सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः। सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः। सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः। ब्राह्मणक्षत्रियविशां। ब्राह्मणक्षत्रियविशां। शूद्राणां च परन्तप। शूद्राणां च परन्तप। कर्माणि प्रविभक्तानि। कर्माणि प्रविभक्तानि। स्वभावप्रभवैर्गुणैः। स्वभावप्रभवैर्गुणैः। ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप। ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप। कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः। कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः। ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप। कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः। ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप। कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः। शमोदमस्तपः शौचम्। शमोदमस्तपः शौचम्। क्षान्तिरार्जवमेव च। क्षान्तिरार्जवमेव च। ज्ञानं विज्ञानमास्तिक्यम्। ज्ञानं विज्ञानमास्तिक्यम्। ब्रह्मकर्म स्वभावजम्। ब्रह्मकर्म स्वभावजम्। शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च। शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च। ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम्। ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम्। शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च। ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम्। शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च। ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम्। शौर्यं तेजो धृतिर्दाक्ष्यम्। शौर्यं तेजो धृतिर्दाक्ष्यम्। युद्धे चाप्यपलायनम्। युद्धे चाप्यपलायनम्। दानमीश्वरभावश्च। दानमीश्वरभावश्च। क्षात्रं कर्म स्वभावजम्। क्षात्रं कर्म स्वभावजम्। शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनम्। शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनम्। दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम्। दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम्। शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनम्। दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम्। शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनम्। दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम्। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्।